श्रीगुरुभ्यो नमः। वन्दे वेदान्तदेशिकं। श्रीगोदास्तुतौ षड्विंशतितमः श्लोकः। अत्र गोदायाम् आचार्यस्थानम् आरोप्यते कविना। अत्रापि पूर्ववत् यथा शोणाधरेऽपि इत्यारभ्यमाणे श्लोके यथा गोदादेवी तां नदीरूपां स्तौति, तद्वदत्रापि गोदानाम्नि काचित् विलक्षणा अलौकिकी नदी इति मन्तव्यं। संसारो नाम कालकूटस्य विषहारी काचित् विशिष्टा नदी इति प्रतिपादयति कविः। एवञ्च अत्र कालमेघेषु अम्बुः अथवा जलं भवति। वृष्टिकाले मेघेषु सौधामिन्यः प्रभासन्ते खलु, तदनु वृष्टिर्भवति, तया वृष्ट्या नद्यः प्रपूर्यन्ते। एषा प्रक्रियापि कविः स्वस्य विलक्षणशैल्या निरूपयति अस्मिन् श्लोके। आदौ श्लोकं शृणुमः। रङ्गे तटिद्गुणवतो रमयैव गोदे, कृष्णाम्बुदस्य घटितां कृपया सुवृष्ट्या, दौर्गत्य दुर्विषविनाश सुधानदीं त्वां सन्तः प्रपद्य शमयन्त्यचिरेण तापान्। अन्वयस्तावत् गोदे रङ्गे स्थितस्य इति अध्याहार्यं। रङ्गे स्थितस्य रमयैव तटिद्गुणवतोः कृष्णाम्बुदस्य कृपया सुवृष्ट्या घटितां दौर्गत्य दुर्विष विनाश सुधानदीं त्वां सन्तः प्रपद्य अचिरेण तापान् शमयन्ति। गोदे इत्यत्र सम्बोधनं रङ्गे, रङ्ग इति क्षेत्रविशेषः, तत्स्थानकः अयं रङ्गेशः। रङ्गे रमयैव लक्ष्म्या एव तटिद्गुणवतः मेघेषु जायमानः विद्युत्प्रसारः। तटित् शब्देन तस्य व्यवहारः। तटित् शब्दस्य नैके पर्यायवाचिशब्दाः सन्ति। शम्पा, शतहृदा, ह्रादिनी, ऐरावती, क्षणप्रभा, तडित्, सौदामिनी, विद्युत्, चञ्चला, चपला, ह्लादिनी इत्यादि। अत्र गुणशब्दः अर्थात् तटित् गुणवतः इत्युक्तत्वात् गुणशब्दस्यापि स्वभावः इति एको अर्थः, रज्जुः दाम इति अपरः अर्थः। विद्युदेव दामवत् धृतवतः इति भावः। अत्र कविनयः स्वरसः। अत्र तडित् इति रमया इत्युक्तत्वात् रमा एव, लक्ष्मी एव तडित् रूपा, तया सहितः इति भावः। भगवान् कालमेघः, तत्र विद्युतः उपस्थितिस्तु स्वाभाविकी खलु। एवमत्र तटिद्वल्लीसदृशलक्ष्मीसंश्लिष्टदेहस्य इत्यर्थः रुचिकरः भवति अत्र। एवञ्च अग्रे कृष्णाम्बुदस्य, कृष्णवर्णीयः जलभरितः मेघः, अम्बुसदृशकृष्णस्य इत्यर्थः। कृपया, तस्य भगवतः दयया, सुवृष्ट्या शोभनया वृष्ट्या, घटितां निर्मितां, दौर्गत्य दुर्विष विनाश सुधानदीं त्वाम् इत्युक्तमग्रे। दुर्गतेः इदं दौर्गत्यं भवति, दुस्सहः संसारः, दुर्विषः कालकूटः, विनाश सुधानदी, विषस्य विनाशकारिणी सुधा, सुधा एव नदी, नदीरूपा गोदा इति भावः अत्र। सुधापदेन यन्निर्दिष्टं तस्याः वाक् इत्यपि अर्थः सम्भवति। तादृशीं वाग्रूपनदीमिति प्रपद्य आश्रित्य अथवा नद्याम् अस्याम् अवगाह्य सन्तः ज्ञानिनः ऋषयः अचिरेण अविलम्बेन तापान्, संसारक्लेशरूपतापान् शमयन्ति, उपशमयन्ति, उपशमनं प्राप्नुवन्ति इति। लौकिकी वृष्टिस्तु भौतिकतापं नाशयति। अत्र वाग्रूपा नदी, सुधानदी गोदायाः ज्ञानिनां तापान् शमयति इति। आहत्य तात्पर्यं संसाररूपकालकुटविषं
परिहर्तुं ज्ञानिनः किं कुर्वन्ति इति प्रतिपादयति कविः। रङ्गनाथः जलपूर्णमेघः तम् आवृत्य तिष्ठति, तडित्रूपा लक्ष्मीः अनयोः करुणया सुवृष्टिर्जायते, तया वृष्ट्या सम्भूता संसारविषविनाशिनी काचित् विलक्षणा गोदानाम्नी सुधानदी। अत्र पुनः अस्याम् अलौकिकनद्यां वागेव धारा। तेषु वचनेषु प्रपद्य अवगाह्य अथवा सम्यगालोड्य ज्ञानिनः शीघ्रगत्या स्वस्वतापान् परिहरन्ति इति अस्य श्लोकस्य तात्पर्यम्। अग्रिमे भागे 27तमः श्लोकः चर्च्यते। निगमान्तमहादेशिकाय नमः। रङ्गे तटिद्गुणवतो रमयैव गोदे, कृष्णाम्बुदस्य घटितां कृपया सुवृष्ट्या, दौर्गत्यदुर्विषविनाश सुधानदीं त्वां सन्तः प्रपद्य शमयन्त्यचिरेण तापान्।